प्रभं तत्र कल्पतरुध्यानं नियतं प्रेमवर्षिणं माणिक्यशिखरालम्बे तन्मध्ये मणिमण्डपं नानारत्नगणचित्रं सर्वतु सुविराजितं नानारत्नरसचित्रवितानैरुपशोभितं रत्नतोरणगोपुरं माणिक्याच्छादनान्वितं कोटिसूर्यसमाभासं विमुक्तं सत्तरङ्गकैः तन्मध्ये रत्नखचितं सर्वसिंहासनं इदमासनं देवेव सर्वबीजामिदं ततः आत्मस्थाय परं शुद्धम् आसनं कल्पयाम्यहम् स्वागतं स्वागतं कृतार्थोऽनुग्रहीतोऽस्मि सबलं जीवितं मे यथागतोऽसि देवेश जगानन्दमयाभ्यया एतत्पाद्यं तद्भक्तिभूषणपरमानन्दसंप्लवः तस्य ते परमेशान पद्यं शुद्धाय कान्तते इदमर्घ्यं तापत्रयहरं दिव्यं परमानन्दलक्षणं तापत्रयाविमोक्षाय प्रवार्यं कल्पयाम्यहम् इदमाचमनीयं वेदानामपि वेदाय देवानां देवतात्मने आचमं कल्पयामीशा शुद्धानां शुद्धिहेतवे एषमनुपर्कः सर्वकल्मषहानाय परिपूर्णं स्वधात्मकं मधुपर्णमिमं देव कल्पयामि प्रसीद मे इदं पुनराचमनीयम् उच्छिष्टोऽपि अशुचिर्वापि यस्य स्मरणार्थः शुद्धिमानोऽपि तस्मै ते पुनराचमनीयकम् इदं स्नानीयं परमानन्दबोधाभिनिमाज्ञनिजमूर्तये सर्वभाङ्गमिदं स्नानं कल्पयाम्यहमीश्वरे हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिकान्त राधाकान्त नमोऽस्तु ते जय श्री कृष्ण चैतन्य प्रभु नित्यानन्द श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृन्द हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे శ్రీకృష్ణుని అష్టోత్తరం చదువుతాము. సో మేము చదివినప్పుడు మీరు కూడా రిపీట్ చేయొచ్చు. ఓం శ్రీకృష్ణాయ నమః. ఓం శ్రీకృష్ణాయ